భగవంతుడికి అలా చెప్పిన తర్వాత వాడు చతుర్థ అనేవాడు ఆ పుణ్యాలు ఏవైతే ఉందో जातां जनिष्यमानां चादरणं मे गोपाय नमस्ते तनोजाय सार्वभौमाय मङ्गलं वेद पुण्यश्लोकाय मङ्गलम् आनन्दगर्तं यो रविस्रवन्तो नः मुखे शुद्धाचमनीयं समर्पयामि ॐ तद्ब्रह्म ज्योतिरसोऽहमृतं ब्रह्मभूद्भवस्वरोम् अथैतं विष्णवे चरन्निरूपति यज्ञ एवान्ततः प्रतिष्ठति वज्रनखाय विद्महे तीक्ष्णदग्मुषाय धीमस्य सकुटुम्बस्य सबान्धवस्य श्रीमानस्य मस्बान्धवस्य क्षेमस्थैर्यधैर्यविजयाभयाय आरोग्यापाराभिवृद्धिरस्तु तथास्तु मुजीबुर रहमान ओम सलमान नाम व्यक्त्याः सहकुटुम्बस्याः उष्णा रहमान नाम व्यक्त्याः सहकुटुम्ब विश्वक्षरपुत्रस्याः वह महमत् महाबाबु वनीरा नाम व्यक्त्याः सहकुटुम्बस्याः आयुष्यामित्यतमस्य यजमानस्याः देवांशनाम व्यक्त्याः सहकुटुम्बस्याः पारिभ्ये नाम व्यक्त्याः धर्मज्ञस्याः ऋषिनाम व्यक्त्याः यजमानस्याः प्रमुखे समेतस्याः साधवः महत् नाम व्यक्त्याः सुपुत्रस्याः पुण्यक्षणाम व्यक्त्याः सहकुटुम्बस्याः यजमानस्याः सुपुत्रस्याः तस्याः सपवास्याः सहस्रक्षेमस्त्रगधनदेव्य आभिराधिभ्यादि औस्वर्या अकुंठत वाग्धेकरीयोग्यतमलग्नक्षेत्रस्य संपूर्ण देह आरोग्यतमलग्नक्षेत्रस्य संपूर्ण आयुष्याभिवृद्धिरस्य सकल कार्यादि दिग्विजयतावलावाप्तिरस्य कल्पनादि अन्नतोन्नतात् अधिकारियुक्तमलग्नक्षेत्रस्य अस्के शवानस्याः राजेश्वरी नाम व्यक्त्याः परिबलवतस्य आचार्य नाम व्यक्त्याः सहकुटुम्बस्य वैभवस्य रामचंद्र नाम व्यक्त्याः साईश्वरी नाम व्यक्त्याः धर्मसत्रस्य श्रीमत् नाम व्यक्त्याः पूर्णभजन శుభం సంబరం జీవి మాల్ తో ప్రారంభం. ప్రతి 10,000 రూపాయల షాపింగ్ పై 149 రూపాయలకే డఫల్ బ్యాగ్, 15,000 రూపాయల షాపింగ్ పై 549 రూపాయలకి 20 ఇంచెస్ సూట్ కేస్, 25,000 రూపాయల షాపింగ్ పై 749 రూపాయలకే 24 ఇంచెస్ సూట్ కేస్, 30,000 రూపాయల షాపింగ్ పై 949 రూపాయలకే 28 ఇంచెస్ సూట్ కేస్ పొందండి. ఇంకా షాపింగ్ పై గిఫ్ట్ వోచర్ ఉచితంగా పొందండి. జీవి మాల్, విజయ్ విహార్ సెంటర్, ఆర్ఆర్ పేట, ఏలూరు.